श्रीगायत्री अष्टोत्तरशतनामावळिप्रारम्भः ॐ श्रीगायत्र्यै नमः ॐ जगन्मात्रे नमः ॐ परब्रह्मस्वरूपिण्यै नमः ॐ परमार्धप्रदायै नमः ॐ जप्यायै नमः ॐ ब्रह्मतेजोविवर्धिन्यै नमः ॐ ब्रह्मास्त्ररूपिण्यै नमः ॐ भव्यायै नमः ॐ त्रिकालध्येयरूपिण्यै नमः ॐ त्रिमूर्तिरूपायै नमः ॐ सर्वज्ञायै नमः ॐ वेदमात्रे नमः ॐ मनोन्मन्यै नमः ॐ बालिकायै नमः ॐ तरुण्यै नमः ॐ वृद्धायै नमः ॐ सूर्यमण्डलवासिन्यै नमः ॐ मन्देहदानवध्वंसकारिण्यै नमः ॐ सर्वकारणायै नमः ॐ हंसारूढायै नमः ॐ वृषारूढायै नमः ॐ गरुडारोहिण्यै नमः ॐ शुभायै नमः ॐ षट्कुक्षै नमः ॐ त्रिपदायै नमः ॐ शुद्धायै नमः ॐ पञ्चशीर्ष्याय नमः ॐ त्रिलोचनायै नमः ॐ त्रिवेदरूपायै नमः ॐ त्रिविधायै नमः ॐ त्रिवर्गफलदायिन्यै नमः ॐ दशहस्तायै नमः ॐ चन्द्रवर्णायै नमः ॐ विश्वामित्रवरप्रदायै नमः ॐ दशायुधरायै नमः ॐ नित्यायै नमः ॐ सन्तुष्टाय नमः ॐ ब्रह्मपूजितायै नमः ॐ आदिशक्त्यै नमः ॐ महाविद्यायै नमः ॐ सुषुम्नाख्यायै नमः ॐ सरस्वत्यै नमः ॐ चतुर्विंशत्यक्षराध्यायै नमः ॐ सावित्र्यै नमः ॐ सत्यवत्सलायै नमः ॐ सन्ध्यायै नमः ॐ रात्र्यै नमः ॐ प्रभाताख्यायै नमः ॐ साङ्ख्याय न कुलोद्भवाय नमः ॐ सर्वेश्वर्यै नमः ॐ सर्वविद्यायै नमः ॐ सर्वमन्त्रादये नमः ॐ अव्ययायै नमः ॐ शुद्धवस्त्रायै नमः ॐ शुद्धविद्यायै नमः ॐ शुक्लमाल्यानुलेपनायै नमः ॐ सुरसिन्धुसमायै नमः ॐ सौम्यायै नमः ॐ ब्रह्मलोकनिवासिन्यै नमः ॐ प्रणवप्रतिपाद्यार्धायै नमः ॐ प्रणतोद्धरणक्षमायै नमः ॐ जलाञ्जलिसुसन्तुष्टायै नमः ॐ जलगर्भायै नमः ॐ जलप्रियायै नमः ॐ स्वाहायै नमः ॐ स्वधायै नमः ॐ सुधासंस्थायै नमः ॐ श्रौषड्व नमः ॐ सुरभ्यै नमः ॐ षोडशकलायै नमः ॐ मुनिबृन्दनिषेवितायै नमः ॐ यज्ञप्रियायै नमः ॐ यज्ञमूर्त्यै नमः ॐ सृक्सुवाद्यरूपिण्यै नमः ॐ अक्षमालाधरायै नमः ॐ अक्षमालासंस्थायै नमः ॐ अक्षराकृत्यै नमः ॐ मधुच्छन्द्रऋषिप्रीतायै नमः ॐ स्वच्छन्दायै नमः ॐ छन्दसां निधये नमः ॐ अङ्गुलीपर्वसंस्थानायै नमः ॐ चतुर्विंशतिमुद्रिकायै नमः ॐ ब्रह्ममूर्त्यै नमः ॐ रुद्रशिखायै नमः ॐ सहस्रपरमायै नमः ॐ अम्बिकायै नमः ॐ विष्णुहृद्गायै नमः ॐ अग्निमुख्यै नमः ॐ शतमध्यायै नमः ॐ दशावराय नमः ॐ सहस्रदळपद्मस्थायै नमः ॐ हंसरूपायै नमः ॐ निरञ्जनायै नमः ॐ चराचरस्थायै नमः ॐ चतुरायै नमः ॐ सूर्यकोटिसमप्रभाय नमः ॐ पञ्चवर्णमुख्यै नमः ॐ धात्र्यय नमः ॐ चन्द्रकोटिशुचिस्मितायै नमः ॐ महामायायै नमः ॐ विचित्राङ्ग्यै नमः ॐ मायाबीजनिवासिन्यै नमः ॐ सर्वयन्त्रात्मिकायै नमः ॐ सर्वतन्त्ररूपायै नमः ॐ जगद्धितायै नमः ॐ मर्यादापालिकायै नमः ॐ मान्यायै नमः ॐ महामन्त्रफलप्रदायै नमः इति श्रीगायत्र्यष्टोत्तरशतनामावलिसम्पूर्णम्